सहजां चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदो महावः त्वां महावः जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयं गामश्चं पुरुषानहम् अस्य पूर्वारथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपायये श्रीमार्देवीयुषतां काङ्क्षोस्मितां हिरण्यप्राकारमात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपायये श्रियम् चन्द्रां प्रभासं यशसा यलन्तीं श्रियं लोके देवयुष्टामुदारां त्वां पद्मिनीं शरणं प्रपत्ते अलक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसो यधियातो वनस्पतिस्तव वृक्षोऽखबिल्लव तस्य फलानि तपसा नुदन्तु या अन्तरायाश्च बाहालक्ष्मी उपेतु मां दैवशकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रे अस्मिन् कीर्तिं वृद्धिं ददातु मे।